बंद कर दे, पर्याय कर। कल्ली कल्ली। पुण्यावाचनं ओम पुण्याहं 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 अतः विशेषतः नागस्य भूत्रत्तन्नां तदेव वीरवर्मणं तस्य धर्मपत्नीं शौर्यवीरवर्मण्यानां दम्पतीपतिपत्नी शौलं वीरवर्मण्यानां दम्पतीपतिपत्न्योः अत्यदेव साङ्गभूताष्टभुजा दुर्गा देव्यानाम् अनन्तकोटिशुभाशीर्वादप्राप्तये विशेषतः चतुर्थवार्षिकप्रतिष्ठा नानाविधद्रव्याणाम् अभिषेचन कर्मारम्भः क्रियते, महाभिषेक कर्मारम्भः क्रियते। यदा तदा तदा ग्रहनक्षत्राणां मृतयोगेषु सर्वे नवग्रहाः सम्यक् रूपेण एकादशस्था फलदा भवन्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु, शुभानिशं भवतु। हस्ते मन्त्रस्वं गृहीत्वं चक्रगदेषु चापपरिघां शूलं भुषण्डे संघं सन्दधतीं हरैश्रीमयां सर्वाङ्गभूषावृतां नीलास्मद्विधिमाश्यपाददशकां सेवे महाकालिकां यामास्तौत्सविदेहरौ कमलजो आन्दुं मधुं कैटभम्। ओम भूर्भुवस्सराजादिश्रेष्ठभुजादुर्गायै नमो नमः। मंत्रभक्तिपूर्वकं पुष्पाञ्जलिं समर्पयामि। अभी हम पूरा।